मुनित्रयं नमस्कृत्य तदुक्ते परिभाव्य च व्याकरणसिद्धान्त औषधीयं विरच्यते। अग्रिमं सूत्रं तत्र ङि प्रत्यय विधायकानि सूत्राणि वर्तन्ते स्थिति प्रत्यय प्रकरणे। तेषु कानिचन सूत्राणि अवशिष्टानि सन्ति। अग्रिमं सूत्रं वर्तते पत्युर्नो यज्ञसंयोगे पतिशब्दस्य नकारादेशः स्यात् यज्ञेन सम्बद्धे। अनेन सूत्रेण नकारादेशः विधीयते, यज्ञेन सह सम्बन्धः, यज्ञेन सह फलभोक्तृत्वेन, यज्ञफलभोक्तृत्वेन सम्बन्धे इति। ङि प्रत्ययः भवति। एवञ्च वसिष्ठस्य पत्नी पतिशब्दः पत्युः नकारादेशः अन्त्यस्य कारस्य स्थाने नकारादेशे पत्न स्त्री प्रत्यये कृते पत्नी इति रूपम्। तत्कर्तृकस्य यज्ञस्य फलभोक्त्री इत्यर्थः। वसिष्ठकर्तृकस्य यज्ञस्य फलभोक्त्री या सा वसिष्ठस्य पत्नी भवति। दम्पत्योः सहाधिकारात्। कथम् इति चेत् दम्पत्योः यज्ञे सहाधिकारः, अतः द्वौ अपि अधिकृतौ इत्यतः द्वयोः अपि फलभोक्तृत्वं वर्तते। एवञ्च यज्ञफलभोक्तृत्वे नकारादेशः पत्नी इति रूपम्। फलभोक्तृत्वं नास्ति चेत्, तत्र यज्ञेन सम्बन्धः नास्ति चेत् तदा पत्नी इति रूपमपि न भवति। अग्रे तत्सम्बद्धमेव सूत्रम् अग्रिममपि। विभाषा सपूर्वस्य पतिशब्दान्तस्य सपूर्वस्य प्रातिपदिकस्य नो वा स्यात् नकारादेशः विकल्पेन भवति। पतिशब्दान्तः सपूर्वः, पूर्वपदं किमपि भवेत्, पतिशब्दान्तः भवेत्, तादृशस्य प्रातिपदिकस्य नकारादेशः विकल्पेन भवति। गृहस्य पतिः अथवा गृहस्य पतिः, गृहपतिः अथवा गृहपत्नी। सर्वत्र यदा नकारादेशः क्रियते, पतिशब्दस्य पूर्वस्मिन् उदाहरणेपि नकारादेशे कृते पत्न इति रूपं जातम्। इदानीं नकारान्तः इति कारणेन ऋन्नेभ्यो ङि इति सूत्रेण ङि प्रत्ययः। अतः एव अत्र स्त्रीप्रत्ययः न उक्तः वृत्तौ। पतिशब्दस्य नकारादेशस्य यज्ञेन सम्बन्धे इत्येतादेव उक्तम्। किमर्थं स्त्रीप्रत्ययः न उक्तश्चेत् तत् अन्येन प्राप्तः वर्तते, ऋन्नेभ्यो ङि इति सूत्रेण। एवम् अग्रिमेपि विभाषा सपूर्वस्य इत्यत्रापि नकारादेशे कृते नकारान्तत्वात् ऋन्नेभ्यो ङि इत्यनेन ङीपि गृहपत्नी इति रूपं, विकल्पेन इत्यतः गृहपतिः इत्यपि रूपं भवति। अनुपसर्जनस्य इति इह उत्तरार्थम् अनुवृत्तम् अपि न पत्युः विशेषणं किन्तु तदन्तस्य। अनुपसर्जनस्य इति अचिकारसूत्रं वर्तते। तस्मिन् अधिकारे एव एतानि सर्वाणि सूत्राणि वर्तन्ते। तत्तु पतिशब्दस्य विशेषणं न, किन्तु प्रतिशब्दान्तस्य विशेषणं। प्रतिशब्दान्तः अनुपसर्जनः भवेत् इति अर्थः। तेन बहुव्रीहौ अपि, अतः बहुव्रीहि समासश्चेदपि यत्र पतिशब्दः उपसर्जनं भवति चेदपि पतिशब्दान्तस्य अनुपसर्जनत्वमेव इष्टं। पतिशब्दः उपसर्जनं भवति चेदपि इदं सूत्रं प्रवर्तते। यतः अनुपसर्जनस्य इति पत्युः विशेषणं न, किन्तु पतिशब्दान्तस्य विशेषणं। पत्युः विशेषणं चेत् पतिशब्दः उपसर्जनं न भवेत् इत्यर्थः लभ्यते। तदा बहुव्रीहि समासे
इदं विभाषा सपूर्वस्य इति सूत्रं न प्रवर्तेत। अतः उदाहरणं दीयते दृढपत्नी दृढपतिः। दृढः पतिः यस्याः सा दृढपत्नी अथवा दृढपतिः इत्येव भवितुमर्हति विकल्पेन आदेशः। एवञ्च अत्र पतिशब्दः उपसर्जनं चेदपि नकारादेशः भवत्येव। अग्रे वृषलपत्नी वृषलपतिः। वृषलः पतिः यस्याः सा वृषलपत्नी अथवा वृषलपतिः सपूर्वस्य इति उक्तम्। अतः अत्रापि नकारादेशः भवति। अत्र विभाषा सपूर्वस्य इत्यत्र यज्ञसंयोगः नास्ति। यतः गृहस्य पतिः गृहस्य स्वामी स्वामिनी इत्यर्थे गृहपत्नी अथवा गृहपतिः इति प्रयोगः। पूर्वत्र एव यज्ञसंयोगविषये व्यस्तप्रयोगः वर्तते तदा यज्ञसंयोगः इष्टः। अस्मिन् सूत्रे तु समासे समासस्य विषये उच्यमानमस्ति। यज्ञसंयोगः अत्र न विवक्षितः। एवञ्च स्वामिनी गृहस्य स्वामिनी इत्यर्थे गृहपत्नी। एवं बहुव्रीहि समासे दृढः पतिः यस्याः वर्तते सा दृढपत्नी। वृषलः पतिः यस्याः सा वृषलपत्नी इत्येवम्। एवञ्च वृषलस्य पत्नी वृषलपत्नी इति नास्ति अत्र। इदानीम् अग्रिमः प्रश्नः क्रियते। अथ वृषलस्य पत्नी इति व्यस्ते कथमिति चेत् वृषलस्य पत्नी इति प्रयोगः कथम्? एतादृशप्रयोगाः अपि दृश्यन्ते खलु इति प्रश्नः। किमर्थम् अयं प्रश्नः भवति इति चेत् यज्ञसंयोगे इत्युक्तं तत्र सर्वेषां यज्ञाधिकारो नास्ति। एवं वृषलस्यापि यज्ञाधिकारः न वर्तते। यज्ञाधिकारः नास्ति चेत् तदा यज्ञफलभोक्तृत्वम् अपि वक्तुं न शक्यते। तस्मात् पत्नी इति प्रयोगः यज्ञसंयोगे इत्युक्तं यज्ञसंयोगाभावे पत्नी इति प्रयोगः कथम् इति प्रश्नः। अतः अथ वृषलस्य पत्नी इति व्यस्ते कथम् इति चेत् न पत्नी इव पत्नी इति उपचारात्। तत्र अयं गौणः प्रयोगः पत्नी इव एषापि व्यवहरति इत्यतः पत्नी इति तत्र गौणः प्रयोगः। एवञ्च पाणिग्रहणादि साम्यं वर्तते इत्यतः अत्र तस्यामपि पत्नी इति प्रयोगः गौण्यावृत्त्या भवितुमर्हति। अथवा आचारक्विबन्तात् कर्तरि क्विप् पत्नी इव आचरति इत्यर्थे सनादिप्रत्ययेषु आचारार्थकः क्विप् प्रत्ययः वर्तते। एवञ्च पूर्वमपि हलन्तपुल्लिङ्गप्रकरणे कुमारी इव आचरति इत्यादौ क्विप् प्रत्ययः कृतः आसीत्। अत्रापि पत्नी इव आचरति इत्यर्थे आचारार्थक क्विप् प्रत्यये कृते पत्नी इत्येव रूपम्। तस्मात् पत्नी इति इदानीं धातुः भवति क्विप् प्रत्यये कृते। तस्मात् पुनः कश्चन क्विप् इति कृत् प्रत्ययः योज्यते चेत् तदा पत्नी इत्येव रूपं सिद्ध्यति। अर्थः भिद्यते। इदानीं पत्नी इत्यस्य कः अर्थः? पत्नी इव आचरति या सा पत्नी भवति। एवञ्च क्विबन्तात् आचारक्विबन्तात् कर्तरि कर्तरर्थे क्विप् प्रत्यये कृते अपि पत्नी इति रूपं सिद्ध्यति। एवमपि वृषलस्य पत्नी इत्यत्र पत्नी इति प्रयोगस्य साधुत्वं साधयितुं शक्यते। अस्मिंश्च पक्षे पत्न्यौ पत्न्यः इति इयं विषये विशेषः। किन्तु रूपाणि समानानि न भवन्ति। पत्नी शब्दस्य नदी शब्दः उच्यते पत्नी पत्न्यौ पत्न्यः इति। किन्तु आचारक्विबन्तात् कर्तरि क्विप् चेत् तदा पत्नी शब्दात् पत्न्यौ पत्न्यः इति रूपं भवति। इति रूपभेदः वर्तते। अत्र इयं भवति पत्न्यः इति इयं विषये विशेषः। अयं धातुः इति कारणेन इयं भवति। अग्रे सपूर्वस्य किम्
पूर्वपदं भवेत् तदा नकारादेशः विकल्पेन इत्युक्तम्। यदि पूर्वपदं नास्ति तर्हि किं तदा नकारादेशोऽपि न भवति। उदाहरणार्थं गवां पतिः काचित् स्त्री, तदा गवां पतिः इत्येव प्रयोगः, गवां पत्नी इति प्रयोगः न भवति। किमर्थम्? अत्र समासो नास्ति। पूर्वपदं नाम समासः भवेत्। एवञ्च गवां पतिः स्त्री चेदपि नकारादेशः नास्ति। राष्ट्रपतिः स्त्रीलिङ्गे एवं राष्ट्रस्य पतिः काचित् स्त्री चेत् राष्ट्रपतिः अथवा राष्ट्रपत्नी उभयमपि भवति। पुमानपि भवितुमर्हत्येव। राष्ट्रस्य पतिः कश्चन पुमान् चेत् राष्ट्रपतिः इत्येव रूपं भवेत्। काचित् स्त्री चेदपि राष्ट्रपतिः इति भवितुमर्हति, राष्ट्रपत्नी इत्यपि विकल्पेन भवति इति अनेन सूत्रेण प्राप्यते। अस्तु, अग्रे नित्यं सपत्न्यादिषु पूर्वविकल्प अपवादः। सपत्न्यादिषु नित्यं नकारादेशः भवति। अयं कश्चन गणः, तत्र नित्यं नकारादेशः। उदाहरणार्थं समानस्य सपत्नी इत्यत्र समानशब्दस्य स्थाने स इति आदेशः अपि निपात्यते अनेनैव। समानः पतिः यस्याः सा सपत्नी, द्वितीया पत्नी अस्ति चेत् सा सपत्नी इति व्यवह्रियते। अतः समानः पतिः यस्याः सा सपत्नी। एवं एकः पतिः यस्याः सा एकपत्नी। एवं वीरपत्नी, वीरशब्दः अपि अस्ति अस्मिन् गणे। एवं केचन शब्दाः, एवं भ्रातृशब्दः वर्तते, भ्रातृपत्नी, भ्रातुः, भ्राता सपत्न्यादिषु। एवञ्च सत्यं समासः वक्तव्यः, भ्राता पतिः यस्याः इति अर्थः भवेत्। भ्रातृपत्नी नाम भ्रातुः पत्नी चेत् भ्रातृपत्नी इति भवत्येव, तत्र एवं सूत्रं नापेक्षितम्। अतः भ्राता पतिः यस्याः सा भ्रातृपत्नी। एवं वीरः पतिः यस्याः सा वीरपत्नी। अस्तु, अत्र नित्यं नकारादेशः पूर्वेण विकल्पे प्राप्ते नित्यं नकारादेशः विधीयते। अग्रे पूतक्रतोरैच। पूतक्रतुशब्दः पूतक्रतोः ऐ इति आदेशः भवति ङीप् प्रत्ययः। अस्य स्त्रियाम् ऐ आदेशः स्यात् ङीप् च। पूतक्रतुशब्दस्य ऐ इति आदेशः भवति, ङीप् प्रत्ययः अपि भवति। इयं त्रिसूत्री पुंयोगे एव इष्यते। इतः आरभ्य पूतक्रतोरैच शाकप्यग्नि इति अग्रिमं सूत्रं, मनोरौवा इत्येकं सूत्रं, त्रिसूत्री त्रयाणां सूत्राणां समाहारः। इयं त्रिसूत्री पुंयोगे एव इष्यते। पुंयोगे उदाहरणे स्पष्टं भवति। पुंयोगे नाम अत्र पूतक्रतुः इति कश्चन वर्तते, तस्य पत्नी, तस्य स्त्री इति वक्तुं पूतक्रतोः स्त्री इत्यर्थे पूतक्रतायि इति रूपं। पुंयोगे कश्चन पूतक्रतुः इति भवेत्, तस्य स्त्री, तस्य भार्या इत्यर्थे पूतक्रतायि इति रूपं भवति। अयमेव पुंयोगः इति कथ्यते, पुंसः योगः। यया तु क्रतवः पूताः स्यात् पूतक्रतुरेव सा। एवञ्च पूताः क्रतवः यया सा पूतक्रतुः इत्येव भवति, तत्र स्त्रीप्रत्ययः नास्ति। पूतः क्रतुः येन सः कश्चन वर्तते, पूतक्रतुः इति तस्य नाम। तस्य स्त्री चेत् पूतक्रतायि भवति। यया क्रतवः पूताः सा तु पूतक्रतुः एव। एवञ्च
पुंयोगे एव कश्चन पुमान् भवेत् तस्य भार्या इत्यर्थे एते त्रिभिः सूत्रैः विधीयमानाः प्रत्ययाः सम्बध्यन्ते। अस्तु, एवम् अग्रिमसूत्रेण अपि वृषाकप्यग्निकुसितकुसीदानां वृषाकप्यग्निकुसितकुसिदानाम् उदात्तः इति अग्रिमं सूत्रम्। येषाम् उदात्तः यै आदेशः स्यात् नीप् च। अनेन सूत्रेणापि ऐ इति आदेशः विधीयते, नीप् प्रत्ययः अपि तत् संयोगविशिष्टः नीप् प्रत्ययः च विधीयते। प्रथमम् अस्ति वृषाकपि शब्दः। वृषाकपेः स्त्री वृषाकपायी। वृषाकपिः विष्णुः, एवं हरः हरः विष्णु हर विष्णु वृषाकपि इत्यमरः। शिवः अपि वृषाकपिः, विष्णुः अपि वृषाकपिः। तस्य स्त्री एवं च हरस्य स्त्री पार्वती, पार्वती वृषाकपायी भवति। अथवा लक्ष्मीः, विष्णोः स्त्री लक्ष्मीः, सा अपि वृषाकपायी भवति। अतः वृषाकपायी श्रीगौर्योः इति च इत्यपि अमरे एव अस्ति। एवं अग्नायी, अग्नेः स्त्री अग्नायी। कुसितायी कुसिदायी, कुसितस्य स्त्री कुसितायी, कुसिदस्य स्त्री कुसिदायी। देवता विशेषस्य नामधेये इति व्याख्याने वर्तते। कुसित कुसिद शब्दौ देवतावाचकौ इति कुत्रापि वेदे कुत्रापि प्रयुक्तं भवेत्। एवञ्च कुसितायी कुसिदायी, कुसिद शब्दः ह्रस्वमध्यः न तु दीर्घमध्यः। अयं कुसीद शब्दो न, किन्तु कुसीद शब्दः ह्रस्वमध्यः, दीर्घमध्यः इति न भावनीयम्। अग्रिमं सूत्रं मनोरौवा। मनुशब्दस्य औकारादेशः स्यात् उदात्तैकारश्च वा विकल्पेन। एवञ्च अनेन सूत्रेण औकारादेशः अपि विधीयते, ऐकारादेशः अपि विधीयते विकल्पेन। ताभ्यां सन्नियोगविशिष्टः ङीप् च। ऐकारेण सह ङीप् भवति अथवा औकारेण सह ङीप् भवति विकल्पेन। अतः उभयमपि न भवति, तादृशमपि रूपम् अस्ति। उदाहरणार्थं मनोः स्त्री, मनुः इति कश्चन, तस्य स्त्री मनायी भवितुमर्हति। ऐ आदेशे एचोयवायावः मनायी, औ आदेशे एचोयवायावः मनावि। विकल्पेन इत्यतः मनुः इत्यपि रूपं वर्तते, रूपत्रयं भवति। तत्तु मनोः भार्या इत्यर्थः, मनोः स्त्री मनायी, मनावि, मनुः। अग्रिमं सूत्रं वर्णादनुदात्तात्तोपधात्तो नः। वर्णात् अनुदात्तात् तोपधात् तः नः इच्छेदः। वर्णवाची यः अनुदात्तान्तः तोपधः तदन्तात् अनुपसर्जनात् प्रातिपदिकात् वा ङीप् स्यात् तकारस्य नकारादेशश्च। वर्णवाची, वर्णवाचकः श्वेतादि वर्णाः वर्तन्ते, तादृशः वर्णवाचकः शब्दः अनुदात्तान्तः भवेत्, अनुदात्त स्वरः भवेत् अन्ते, वर्णवाचकः अनुदात्तान्तः। तोपधः, उपधायां तकारः भवेत्। तदन्तात् अनुपसर्जनात्, तदन्तः शब्दः यः सः अनुपसर्जनः भवेत्। वर्णवाचकः इति न उक्तं, वर्णवाचकान्तः अनुपसर्जनः भवेत् इत्युक्तं। तदन्तात् अनुपसर्जनात्, तादृशात् प्रातिपदिकात् किं भवति, विकल्पेन ङीप् प्रत्ययः भवति। उपधायां यः तकारः वर्तते तस्य नकारादेशः अपि भवति इत्येवं कार्यद्वयं विधीयते। उदाहरणार्थं
एत शब्दः श्वेतार्थे श्वेतवर्णः इत्यर्थे विद्यमानः शब्दः अयम् एत इति। एत शब्दः वर्णवाची अस्ति। अयम् अनुदात्तान्तः अर्थात् तकारोत्तरवर्ती यः अकारः सः अनुदात्तः। अतः अनुदात्तान्तः शब्दः अयं। तोपथः उपधायां तकारः वर्तते। एवम् अनुपसर्तदन्तात् अनुपसर्जनात् प्रातिपदिकात् एवं च एत इत्यस्मात् ङीप् भवति तकारस्य नकारादेशः विकल्पेन। अतः एनी इति रूपं। नकारादेशः अपि नास्ति ङीप् अपि नास्ति चेत् एता इति रूपम्। इत्येवं रूपद्वयं भवति। श्वेता गौः इति वदामः तद्वत् एता गौः एनी गौः इति भवेत्। अग्रे रोहिणी रोहिता। रोहित शब्दः वर्तते रक्तवर्णवाचकः। अयमपि तोपथः अस्ति अनुदात्तान्तः। अतः विकल्पेन टाप् भवति चेत् रोहिणी अथवा रोहिता। विकल्पेन ङि पक्षे टाप्। वर्णानां तणतीनीतान्तानाम् इति फिट् सूत्रेण आद्युदात्तः। कथं वयम् अनुदात्तान्तः इति निर्णीतम् इति चेत् तत्र फिट् सूत्राणि वर्तन्ते। फिष् नाम प्रातिपदिकं। फिष् इति प्रातिपदिकस्य प्राचीनानां संज्ञा। प्रातिपदिकस्वरसम्बद्धानि सूत्राणि फिट् सूत्राणि इति कथ्यन्ते। तत्र विद्यमानं सूत्रं वर्णानां तणतीनीत् तणतीनीतान्तानाम् इति। अन्ते तणतीनीत् एते वर्तन्ते चेत् तदा आदिः उदात्तः भवति इत्यर्थः। आद्युदात्तश्चेत् अन्ये वर्णाः अनुदात्ताः भवन्ति। अतः अयम् अन्तोदात्तः इति निर्णीयते। अतः एत इत्यत्र एकारः उदात्तः। अवशिष्टः यः वर्णः अस्ति तकारोत्तरवर्ती अकारः सः अनुदात्तः। अस्तु इति फिट् सूत्रेण अयम् आद्युदात्तः। त्रेण्या शरल्या इति गृह्यम् इति गृह्यसूत्रे कश्चन प्रयोगः कृतः। त्रेण्या शरल्या इति। अत्र त्रीणि एतानि अस्याः यस्याः इति बहुव्रीहिः। अत्र सूत्रे त्रीणि एतानि एतशब्दः प्रयुक्तः। समस्ते पदे त्रेण्या त्रेणी शब्दः वर्तते। अर्थात् ङी प्रत्ययः कृतः अस्ति तकारस्य नकारादेशः अपि कृतः वर्तते। इदमपि रूपं सिद्ध्यति। कथं सिद्ध्यति इति चेत् पूर्वं किमुक्तमस्ति वर्णान्तात् अनुपसर्जनात् इति वर्तते। वर्णशब्दः उपसर्जनं भवितुमर्हति। वर्णान्तः अनुपसर्जनः भवेत्। नाम पुनः अत्र समासः भवति चेत् तदा स्त्रीप्रत्ययः न भवति। वर्णवाचकः उपसर्जनं चेत् ङी प्रत्ययः तकारस्य नकारादेशः भवति। एवञ्च गृह्यसूत्रे यः प्रयोगः वर्तते त्रेण्या शलल्या इति। अत्र एतशब्दः बहुव्रीहि समासः इति कारणेन एतशब्दः उपसर्जनः भवति। उपसर्जनं चेत् उपसर्जनं भवति। उपसर्जनं चेदपि ङी प्रत्ययः तकारस्य नकारादेशः भवत्येव। एवञ्च त्रेण्या शलल्या इति गृह्यसूत्रं। त्रीणि एतानि एतान्यस्याः एतानि अस्याः इति बहुव्रीहिः। अनुदात्तात् किं श्वेता। वर्णवाची यः अनुदात्तान्तः इति उक्तमस्ति। अनुदात्तात् इति किमर्थम् उक्तं चेत् श्वेतशब्दः अनुदात्तान्तो न। कथं ज्ञातं घृतादीनां च इति फिट् सूत्रेण अन्तोदात्तः अयम् अन्तोदात्तः। अन्तोदात्तः नाम प्रथमः वर्णः अनुदात्तः भवति इत्यर्थः। अतः श्वेता इत्यत्र श्वे यः एकारः अस्ति सः अनुदात्तः। तकारोत्तरवर्ती अकारः उदात्तः। एवञ्च
अन्तोदात्त वर्णवाची यः अनुदात्तान्तः इति उक्तम्। अनुदात्तस्वरः अन्ते भवेत्, किन्तु अयम् अत्र अनुदात्तस्वरः आदौ वर्तते। अतः अनेन सूत्रेण ङीप् अपि न भवति, तकारस्य नकारादेशः अपि न भवति। अतः इत्येव अकारान्ताद् इत्येव शितिः स्त्री शितिशब्दः वर्तते। अयमपि श्वेतवर्णवाचकः एव। अत्र उपधायां तकारोऽपि अस्ति, किन्तु अयं शब्दः इकारान्तः न त्वकारान्तः। अतः ङीप् प्रत्ययः तकारस्य नकारादेशस्य न भवति। अग्रे पिशङ्गादुपसङ्ख्यानं, पिशङ्गशब्दादपि विकल्पेन ङीप् भवति इति वक्तव्यम्। पिशङ्गी पिशङ्गा, अत्र ङीप् प्रत्ययः अप्राप्तः अनेन सूत्रेण विधीयते। एवम् असित पलितयोः न, असितशब्दः तोपथः, पलितशब्दः अपि तोपथः, अनयोः ङीप् तकारस्य नकारादेशस्य न भवतः। असितशब्दः कृष्णवर्णवाचकः, पलितशब्दः श्वेतवर्णवाचकः। किञ्च पूर्वेण सूत्रेण प्राप्ते निषेधः क्रियते। छन्दसि क्रमेके, छन्दसि अनयोः असित पलितशब्दयोः क्न इति आदेशः भवति, ङीप् प्रत्ययः अपि भवति इति केचन वदन्ति, केचन आचार्याः वदन्ति। अतः असिक्नी असिक्नियामरुद्वृथे इति छन्दसि वेदे अस्ति। असिक्नी इति असितशब्दस्य कनादेशः भवति, ङीप् प्रत्ययः अपि भवति वेदे। असिक्नी एवं पलित्नी। अवदात शब्दस्तु न वर्णवाची किन्तु विशुद्धवाची। अवदात शब्दस्य किमर्थं ङीप् न भवति इति चेत् अयं वर्णवाचकः शब्दः न, किन्तु विशुद्धिः इत्यर्थः। अतः वर्णवाचकः न इत्यतः ङीप् न भवति, तेन अवदात इत्येव। अत्र टाप् प्रत्ययः एव भवति। अस्तु, अग्रे अन्यतो ङीष्। एतावत्पर्यन्तं ङीप् प्रत्ययविधायकानि सूत्राणि उक्तानि। इतः परम् अन्यतो ङीष् इत्यतः आरभ्य ङीष् प्रत्ययस्य अधिकारः आरभ्यते। इतः परं प्रायः ङीष् प्रत्ययः एव विधीयते। किञ्च अत्र क्रमेण यदि पश्यन्ति, आदौ टाप् प्रत्ययः, टाप् डाप् एतत् सम्बद्धानि सूत्राणि, विशेषेण टाप् सम्बद्धानि सूत्राणि आसन्। ततः अनुपसर्जनाद् इति अधिकारः आसीत्, ङीप् प्रत्ययस्य विधानम् आरब्धम् रण्येभ्यो ङीप् इत्यतः। इदानीं ङीष् प्रत्ययस्य विधानम् आरभ्यते। इतः मध्ये कदाचित् अपवादत्वेन ङीष् आगतः, ङीपः अपवादत्वेन, किन्तु अधिकारस्तु ङीप् प्रत्ययस्य एव आसीत्। इतः परम् अधिकारः ङीष् प्रत्ययस्य। अन्यतः ङीष् इत्युक्तम्। तोपथ भिन्नात्, पूर्वं वर्णवाचकः यः तोपथः इति उक्तमासीत् ङीप् प्रत्ययविधायके सूत्रे। अत्र तोपथ भिन्नात्, तोपथः न, वर्णवाचकः यः अनुदात्तान्तः, अनुदात्तान्तात् प्रातिपदिकात् स्त्रियां ङीष् प्रत्ययः भवति। उदाहरणार्थं पूर्वोक्तभिन्नात् इत्यर्थः। तोपथ भिन्नात् वर्णवाचकात् ङीष्। उदाहरणार्थं कल्माषी इति चित्रवर्णवाचकः अयं, तोपथो नास्ति, अनुदात्तान्तः, अतः ङीपि कल्माषी। एवं सारंगी, लघाबन्ते द्वयोश्च बह्वशो गुरुः इति मध्योदात्तौ एतौ शब्दौ मध्योदात्तौ चेत् अन्ते अनुदात्तस्वरः भवति। अतः अनुदात्तान्ताः भवन्ति एतौ। अग्रे अनुदात्तान्तात् किम्? अनुदात्तान्तात् इति वर्तते, अनुदात्तः अन्ते भवेत् इति। किमर्थम् उक्तं? कृष्णा कपिला इति उदाहरणद्वयं दत्तं। कृष्णशब्दः कपिलशब्दश्च अन्त उदात्तौ, अर्थात् प्रथमः वर्णः कृष्णा इत्यत्र प्रथमः ऋकारः अनुदात्तः भवति।
एवञ्च अन्तोदात्तौ इत्यतः अनुदात्तान्ताः न, अतः अत्र ङीष् प्रत्ययः न भवति, ङीषः अभावे टाप् एव, अतः कृष्णा कृष्णा गौः, एवं कपिला। पलिक्नी, पलिक्नी शब्दस्य कः अर्थः इति पृष्टम्। पलित असीत पलित इति वर्तते। पलितशब्दः श्वेतवर्णवाचकः, एवञ्च पलिक्नी नाम श्वेता इत्यर्थः, श्वेता गौः इति अर्थे। वेदे पलिक्नी इति रूपं भवति, तत्र ङी प्रत्ययः क्रम क्न इति आदेश, क्रमेके इत्यस्ति, क्न इति आदेशः भवति चेत् पलिक्नी इति रूपं, श्वेता इत्यर्थः। यमवर्णस्य प्रसक्तिः, यमवर्णस्य अत्र अस्ति वा? पलिक्नी इत्यत्र एवं ककारः अस्ति खलु, ककारः अस्ति, तस्मात् नकारः वर्तते चेत् तदा इतोप्येकस्य ककारस्य उच्चारणं भवति छन्दसि। पलिक् क लि एकः ककारः अस्ति, इतोप्येकः ककारः उच्चार्यते, पलिक्नी इति उच्चारणं भवति। अयं यः द्वितीयः ककारः वर्तते, अस्य यमः इति नाम। अयमेव यमवर्णः, उच्चारणे कोऽपि भेदः नास्ति, अर्थात् ककारद्वयम् उच्चार्यते, एवञ्च यः द्वितीयः ककारः अस्ति अस्य यमः इति व्यवहारः। तत्र अनुनासिकवर्णे परे पञ्चमः वर्णः, नकारः वर्गपञ्चमः, अनुनासिके वर्णे परे क ख ग घ एतेषाम् एतत् सदृशाः वर्णाः प्रयुज्यन्ते। तत्र ककारः अस्ति, तत् सदृशः अन्यः ककारः प्रयुज्यते नकारे परे, अस्य द्वितीयस्य ककारस्य यमः इति व्यवहारः भवति। अस्तु, अग्रे अग्रिमं सूत्रं षिद्गौरादिभ्यश्च, षिद्भ्यः गौरादिभ्यश्च ङीष् स्यात्, इदं प्रसिद्धं सूत्रं। षित् षकारः इति यस्य सः षित्, षित् शब्दः चेत् अथवा गौरादिगणे विद्यमानाः शब्दाः चेत् तेभ्यः स्त्रियां ङीष् प्रत्ययः भवति। उदाहरणार्थं नर्तकी, अत्र नृत् धातुः, तस्मात् श्वन् इति प्रत्ययः, शिल्पिनि श्वन् इति सूत्रेण श्वन् प्रत्ययः षित्, उकारस्य स्थाने अन इत्यादेशः भवति। एवञ्च नर्तक अनेन सूत्रेण ङीपि नर्तकी इति रूपम्। अत्र एकः अंशः स्मर्तव्यः, शिल्पिनि श्वन् इति सूत्रेण श्वन् प्रत्ययः, शिल्पं नाम कौशलम् इत्यर्थः। यस्याः नर्तनकौशलमस्ति सा नर्तकी भवति। केवलं नृत्यं करोति, नर्तनकौशलं नास्ति चेत् तदा नर्तिका। तत्र श्वन् अपि नास्ति, श्वन् नास्ति चेत् षित् न नर्तकशब्दः, षित् नास्ति चेत् अनेन सूत्रेण ङीष् अपि न भवति। अतः नर्तिका इति रूपमपि शक्यते, नर्तकी इति रूपं शक्यते, अनयोः अर्थभेदः अस्ति। शिल्पिनी नर्तकी, तदभावे नर्तिका। एवं गौरादिगणे शब्दाः वर्तन्ते, तेभ्यः अपि ङीष् भवति। गौरी, उमाकात्यायनी गौरी इति अमरः। अनडुहः स्त्रियाम् आम् वा, अनडुः शब्दस्य स्त्रियाम् आम् भवति विकल्पेन। अनडुहि अयं शब्दः गौरादिगणे विद्यमानः, अथवा अनड्वाहि आमि कृते। पिप्पल्यादयश्च आकृतिगणः अयम्। तत्र पिप्पल्यादयः अपि अस्मिन् गौरादिगणे एव वर्तन्ते, अयम् आकृतिगणः इत्युक्ते। एवञ्च पिप्पली,
अन्ये बहवः अत्र शब्दाः सन्ति। गौरमत्स्य मनुष्य शृंग गवय हय मुकय गौतम अनड्वाहि अनडुहि तरुण तलुनश्वन् इति पठित्वा पिप्पल्यादयः पठिताः। एवञ्च गौरादयः केचन वर्तन्ते। ततः परं पिप्पल्यादयश्च इति ग इति लिखितमस्ति। गणसूत्रम्। अत्र गौरादिः कश्चन गणः, तस्मिन् गणे पठितं सूत्रं गणसूत्रं भवति। अतः पिप्पल्यादयश्च इति गणसूत्रं। तस्मिन् गणे पुनः केचन शब्दाः सन्ति। पिप्पली, हरितकी, कोशातकी, पृथिवी, मातामही एते शब्दाः पिप्पल्यादिगणे विद्यमानाः। अयं गौर आकृतिगणोऽयम् इत्यनेन अयं गौरादिगणः आकृतिगणः। तत्सदृशाः शब्दाः अन्ये केऽपि दृश्यन्ते चेत् अस्मिन् गणे निवेशयितुं शक्यन्ते इत्यर्थः। ततः परम् अस्मिन् गणे गौरादिगणे एव मत्स्य शब्दः वर्तते। अतः तत्सम्बद्धं सूत्रम् अग्रिमम्। इदं तु स्त्रीप्रत्ययविधायकं सूत्रं नास्ति। अत्र संख्यां पश्यन्ति चेदेव ज्ञायते। 6 अध्याये 4 पादे विद्यमानं सूत्रं। स्त्रीप्रत्ययप्रकरणं तु 4 अध्याये अस्ति। अतः तत्सम्बद्धं कार्यम् अनेन सूत्रेण विधीयते इत्यतः इदं सूत्रम् अत्र निविष्टम्। सूत्रं वर्तते सूर्यतिष्यागस्त्यमत्स्यानां य उपधायाः अंगस्य उपधायाः यस्य लोपः स्यात् स चेत् यः सूर्याद्यवयवः। अंगस्य उपधायाः यस्य अंगं मत्स्य इति अंगं प्रत्यये परे उपधायाः यस्य उपधायां यः यकारः वर्तते तस्य लोपः भवति। सह यकारः सूर्याद्यवयवः। एते शब्दाः ये सूत्रे वर्तन्ते सूर्य दिश्य अगस्त्य मत्स्य एतेषामेव यकारस्य लोपः भवति। अन्येषाम् उपधायां विद्यमानस्य यकारस्य लोपः नास्ति। तत्रापि सर्वदा यकारस्य लोपः न। अग्रे वार्तिकानि सन्ति। मत्स्यस्य ञां च मत्स्यशब्दस्य ञाम् अर्थात् ङी प्रत्यये परे स्त्री प्रत्यये परे ङी। अत्र मत्स्यस्य ञां ङी इत्यस्य सप्तमी यकारस्य लोपः भवति। उदाहरणार्थं उदाहरणं अग्रे अस्ति। अन्यानि वार्तिकानि सन्ति तत् पश्यामः। सूर्य अगस्त्ययोः छे च ञां च। सूर्यशब्दस्य अगस्त्यशब्दस्य च छ प्रत्यये परे छ तत् प्रत्ययः ङी इत्यनेन स्त्री प्रत्ययस्य ग्रहणं। छे च ञां च सूर्य अगस्त्ययोः यकारस्य लोपः। अन्यत्र लोपः न भवति। मत्स्यस्य ञां स्त्री प्रत्यये परे एव लोपः। अन्यत्र यकारस्य लोपः न भवति। अतः मत्स्यशब्दस्य किं भवति रूपं मत्स्यी इति भवति। गौरादिगणे विद्यमानः अयं शब्दः। अतः ङीष् प्रत्ययः भवति ञाम् इति उक्तम्। अतः ङीष् प्रत्यये परे यकारस्य लोपे मत्स्य यकारस्य लोपे अकारस्य अपि लोपः भवति। मत्स् इ मत्सि इति रूपम्। सूर्य उदाहरणम् अग्रे अग्रिमपृष्ठे वर्तते। मत्सी दत्तम्। अन्यत् अतिरूप्यकं वार्तिकमस्ति। तिष्य पुष्ययोः नक्षत्राणि यलोपः इति वाच्यम्। तिष्य पुष्यशब्दयोः नक्षत्राणि इत्यस्ति। नक्षत्राणि नाम तत्र इदं नक्षत्रशब्दस्य बहुवचनम् इति न चिन्तनीयम्। नक्षत्राणि अणि अणुप्रत्यये परे इत्यर्थः। तत्र तद्धितप्रत्ययप्रकरणे नक्षत्रसम्बद्धसूत्राणि वर्तन्ते। नक्षत्रेण युक्तः कालः इत्यादि सूत्राणि सन्ति। एवञ्च तस्मिन् अर्थे यः अणुप्रत्ययः नक्षत्राण् नाम नक्षत्रार्थे नक्षत्रसम्बन्धेन विधीयमानः नक्षत्रेण युक्तः कालः इति प्रकरणे यः अणुप्रत्ययः उक्तः तादृश अणुप्रत्यये परे यकारस्य लोपः भवति। उपधायां विद्यमानस्य यकारस्य लोपः भवति इत्यर्थः। बहुवचनमिति न चिन्तनीयं। तुष्यपुष्ययोः नक्षत्राणि इत्यस्ति।
नक्षत्र अणि इति यलोपः इति वाच्यं यकारस्य लोपः भवति इति वक्तव्यम्। मत्स्यशब्दस्य यकारलोपे मत्सी इति रूपं। सूर्य अगस्त्ययोः पूर्वेण वार्तिकेन छे च ञाञ्च इत्युक्तं छे सूरीयः इति रूपं भवति। ञां सूरी इति रूपम्। एवम् अगस्त्यशब्दस्य अगस्तीयः इति छ प्रत्यये परे, अगस्ती इति स्त्री प्रत्यये परे। तिष्य पुष्ययोः तैषः पौषः इति रूपं भवति। तिष्य नक्षत्रेण युक्तः पूर्णमासः तैषः अथवा तिष्ये भवः तैषः। एवं पौषः पुष्य नक्षत्रेण युक्तः पूर्णमासः पौषः अथवा पुष्येण पुष्ये भवः पौषः इति रूपम्। अत्र नक्षत्राणि यलोपः। मातरि अग्रे मातरि शिच्च इति शित्वादेव सिद्धे गौरादिषु मातामही शब्दपाठात् अनित्यः शितां ङीष् इति ज्ञायते। मातरि शिच्च इति वार्तिकम्। एवञ्च तेन एव शित्वं प्राप्तं। शित्वादेव शिद्गौरादिभ्यश्च इत्यनेन ङीष् अपि प्राप्यते। एवं सति मातामही शब्दः पुनः किमर्थं गौरादिगणे पठ्यते इति प्रश्नः। अतः अनेन किं ज्ञाप्यते तेनैव सिद्धे पुनः मातामही शब्दस्य गौरादिगणे पाठात् शित्वनिमित्तकं निमित्तकः ङीष् प्रत्ययः अनित्यः इति ज्ञायते। अर्थात् यत्र शित्वमस्ति सर्वत्र ङीष् प्रत्ययः भवत्येव इति नास्ति। एवं अतः एव मातामही इत्यत्र शित्वमस्ति चेदपि ङीष् न प्राप्तं, तदर्थं गौरादिगणे पाठः कृतः इति। तस्य किं प्रयोजनम् इति चेत् दंष्ट्रा इत्यत्र दंशधातोःष्ट्रन् इति प्रत्ययः,ष्ट्रन् प्रत्यये षकारः इति, अतः शित् दंष्ट्र शब्दः। तत् शित् चेदपि शित्वनिमित्तकः ङीष् प्रत्ययः अनित्यः इति स्वीकारात् दंष्ट्रा इत्यत्र ङीष् प्रत्ययः न भवति, दंष्ट्री इति रूपं न सिद्ध्यति। दंष्ट्रा इत्येव टाप्। दंष्ट्रा दन्तः। अस्तु। चम्पू रामायणे प्रयुक्तः दंष्ट्रा रोचिः, दन्तस्य प्रकाशः। दंष्ट्रा रोचिर्विशदभुवने। अग्रे जानपद कुंड गोण स्थल भाज नाग काल नील कुश कामुक कबरात् वृत्यमत्रा वपना कृत्रिमा श्राणा स्थौल्य वर्णानाच्छादनायो विकार मैथुनेच्छा केशवेशेषु इति सूत्रम्। 11 प्रातिपदिकानि पठितानि, 11 अर्थाः उक्ताः। 11भ्यः प्रातिपदिकेभ्यः जानपदादिभ्यः 11 ये अर्थाः उक्ताः वर्तन्ते तेषु अर्थेषु ङीष् प्रत्ययः भवति, अन्येषु अर्थेषु ङीष् न भवति। अतः वृत्तिः 11भ्यः प्रातिपदिकेभ्यः क्रमात् वृत्त्यादिष्वर्थेषु ङीष् स्यात्। एतेषु ये अर्थाः सूत्रे पठिताः वर्तन्ते 11 क्रमात् तेषु अर्थेषु ङीष् प्रत्ययः भवति। उदाहरणार्थं जानपद शब्दात् जानपद इति प्रथमः शब्दः, प्रथमं प्रातिपदिकं। प्रथमः अर्थः वृत्तिः इति। कुशकामुक कबरात् अत्र समाप्तं। कबरात् इति पर्यन्तं प्रातिपदिकानि उक्तानि। वृत्ति इत्यतः आरभ्य अर्थाः वक्ष्यन्ते। एवञ्च जानपद शब्दात् वृत्त्यर्थे ङीष् भवति इत्येवं प्रत्येकम् अन्वयः कर्तव्यः। तदेव अत्र उक्तं जानपदी वृत्तिश्चेत्। वृत्तिः काचित् जीविका आजीविका चेत् जानपदी, अन्या तु जानपदी। पुनः किं
जानपदी इत्येव दत्तं खलु इति चेत् यद्यपि वृत्तिः इत्यर्थः भवतु अन्यः कश्चन अर्थः भवतु रूपं समानं जानपदी इत्येव, किन्तु स्वरभेदः भवति। उत्सादित्वात् अयन्तत्वेन टिड्ढाणि इति ङीष् आद्युदात्तः, ङीप् आद्युदात्तः। ङीप् प्रत्ययः चेत् आद्युदात्तस्वरः भवति। अतः जानपदी वृत्तिश्चेत् आद्युदात्तो न। जान अन्या चेत् वृत्तिर्न, अन्यस्मिन् अर्थे जानपदी इति प्रयोगश्चेत् तदा सः शब्दः आद्युदात्तो भवति इति स्वरे भेदः। लोके कोऽपि व्यवहारे भेदो नास्ति, स्वरे भेदः भवति अर्थमाश्रित्य। अग्रे कुण्डशब्दात् अमत्रम्, अमत्रं पात्रं, पात्रार्थे कुण्डशब्दात् ङीष् प्रत्ययः भवति। अतः कुण्डी इति रूपं। पात्रान् पात्रार्थात् अन्यस्मिन् कुण्डा इति रूपं। कुडिदाहे इति धातुः पात्रार्थे भाजनं पात्रम् इत्यर्थे कुण्डी इति रूपम्। कुडिदाहे इति धातुः, अतः कुण्डा दहनीया इत्यर्थे कुण्डा इति रूपम्। हाँ, अत्र दत्तमस्ति कुडिदाहे गुरोश्च हलः इति सूत्रेण अप्रत्ययः। यस्तु कुण्डशब्दः अन्यत्रापि प्रयुज्यते। अमृते जारजः कुण्डः, मृते भर्तरि गोलकः इति कुण्डशब्दः अमृते जारात् उत्पन्नः जारजः, भर्तरि अमृते जारात् उत्पन्नः यः सः कुण्डः इति कथ्यते। कश्चन पुरुषः अत्र कुण्डः इति पदेन अभिधीयते, अतः एव मनुष्यजातिवाचकः इत्युक्तम्। तस्मात् यदि काचित् स्त्री जारात् उत्पन्ना काचित् स्त्री चेत् तदा ङीष् भवति, कुण्डी इति रूपम्। एवञ्च तत्तु भवत्येव। अत्र तु भाजनस्य विषये पात्रविषये उक्तं, तत् सः तु अन्यः एव शब्दः। तत्र तु कुण्डी इति जातिवाचक मनुष्यजातिवाचकत्वे अन्येन सूत्रेण ङीष् भवति इति अत्र। यस्तु अमृते जारतः कुण्डः इति मनुष्यजातिवाची शब्दः वाचिनः, ततः जातिलक्षणः ङीष् भवत्येव। अमत्रे हि स्त्रीविषयत्वाद् अप्राप्तः ङीष् विचीयते, न तु नियम्यते। पात्रविषये तत्र ङी प्रत्ययः, स्त्री प्रत्ययः एव न प्राप्तः, ङीष् प्रत्ययः न प्राप्तः, सः अनेन सूत्रेण विधीयते। अतः इदं विधायकं सूत्रं, न तु नियामकम्। अग्रे गोणी आवपनं चेत् जानपद कुण्ड गोण इति तृतीयं। गोणशब्दात् आवपनार्थे ङीष् भवति, अतः गोणी इति रूपं। गोणी नाम यत्र किमपि निक्षिप्यते, आवपनम् ओप्यते निक्षिप्यते अस्मिन् इत्यर्थे गोणी इति। कस्याश्चित् नामा चेत् गोणा। अस्तु, अग्रे गोणस्थल, स्थलशब्दात् अकृत्रिमा चेत् स्थली, कृत्रिमा चेत् स्थल। अकृत्रिमा एवञ्च इदानीन्तनैः तत्र निर्मितं न चेत् स्थली भवति। इदानीन्तनैः जनैः तत्र किञ्चित् निर्माणं कृतमस्ति चेत् तदा स्थला। कृत्रिमा, कृता चेत् कृत्रिमा, अकृता चेत् अकृत्रिमा। स्थली अकृत्रिमा चेत्, कृता चेत् स्थला। परिष्कृता, स्थली इत्यस्यापि भूमिः इत्येव अर्थः, स्थला इत्यस्यापि भूमिः इत्येव अर्थः, किन्तु अपरिष्कृता, कैः इदानीन्तनैः अपरिष्कृता भूमिश्चेत् स्थली, परिष्कृता भूमिः चेत् स्थला। अग्रे एवम् अग्रिमः शब्दः वर्तते भाज। भाजी श्राणा चेत् यवागूः उष्णिका श्राणा इत्यमरः। यवागूः इत्यर्थः श्राणा इति पदस्य। भाजी श्राणा चेत्
भाजा अन्या यवागुः यवागुः चेत् श्राणि केवलं पक्वा काचित् चेत् तदा श्राणा। अग्रे नागशब्दः नागशब्दात् स्थूलार्थे ङीष् नागी स्थूला चेत् नागा अन्या। अत्र गजवाची नागशब्दः नागशब्दः गजवाचकोऽपि वर्तते सर्पवाचकोऽपि वर्तते। गजवाचकः यः नागशब्दः सः शब्दः स्थौल्यगुणयोगात् कस्याश्चित् स्त्रियां स्थौल्यम् अस्ति तदा गजवत् एषा स्थूला इति वक्तुं यदा नागशब्दः कस्याश्चित् स्त्रियां प्रयुज्यते तदा नागी इति प्रयोगः। नागा अन्या यदा सर्पवाचकः नागशब्दः वर्तते सर्पवत् दैर्घ्यम् अस्याः अस्ति इति वक्तुं नागशब्दः प्रयुज्यते तदा नागा इति प्रयोगः। तदेव अत्र उक्तं गजवाची नागशब्दः स्थौल्यगुणयोगात् अन्यत्र प्रयुक्तः अन्यत्र गजादन्यस्मिन् कस्याचित् स्त्रियां प्रयुक्तः नागी इति उदाहरणं भवति। सर्पवाची तु दैर्घ्यगुणयोगात् अन्यत्र प्रयुक्तः प्रत्युदाहरणं नागा इति प्रत्युदाहरणं दैर्घ्यगुणयोगात् कस्याचित् स्त्रियां प्रयुज्यते चेत् तदा प्रत्युदाहरणं भवति। अग्रे काली वर्णश्चेत् काला अन्या वर्णवाचकः चेत् कालशब्दः तदा ङीष् अन्यत्र काला काली कराली च मनोजवाच इति माण्डुक्य मुण्डकोपनिषदि वर्णवाचकश्चेत् काली अन्यत्र काला। नीली अनाच्छादनं चेत् नीला अन्या अनाच्छादनम् आच्छादनं वस्त्रं भवति अनाच्छादनं तद्भिन्नम् एवञ्च वस्त्रादिकं न चेत् तदा नीली इति रूपं नीली काचित् गौः नीला अन्या आच्छादनं चेत् तदा नीला नील्या रक्ता शाटी इत्यर्थः नीला शाटी शाटिका नीलवर्णयुक्ता इत्यर्थः नीला नील्या रक्ता शाटी नीला भवति। अत्र नील्या अन् वक्तव्यः इति अन् नीलशब्दात् अन् नीला। अनाच्छादनेऽपि न सर्वत्र अनाच्छादने इत्युक्तं किन्तु सर्वत्र न क्वचिदेव कुत्र उच्यते वार्तिकानि सन्ति अत्र किन्तु नीलात् ओषधौ ओषधिः इत्यर्थे तत्र ङीष् भवति नीली प्राणिनि च प्राणी तत्र उच्यते चेत् तदापि ङीष् भवति नीली गौः इति। एवं संज्ञायां विकल्पेन ङीष् नीली नीला। अस्तु अग्रे पुनः सूत्रे नीलकुश कुशशब्दः वर्तते कुशशब्दात् अयोविकारार्थे ङीष् अतः अयोविकार अयसः विकारश्चेत् कुशी अन्या कुशा अयोविकारः नो चेत् कुशा इति रूपम्। अग्रे कामुकी मैथुनेच्छा चेत् कामुका अन्या मैथुनेच्छावती चेत् कामुकी धनादि इच्छावती चेत् कामुका। मैथुनेच्छायां ङीष् कामुकी मैथुनेच्छा चेत् कामुका अन्या। कबरी केशानां सन्निवेशश्चेत् कबरा अन्या केशानां सन्निवेशविशेषः अलङ्करणविशेषः चेत् तदा कबरी अन्यत्र कबरा चित्रा इत्यर्थः। अस्तु एवं एतेभ्यः शब्देभ्यः अर्थविशेषे ङीष् प्रत्ययः भवति इति सूत्रस्य अर्थः।
अस्तु अग्रे शोणात् प्राचाम् शोण शब्दात् शोणः रक्तः रक्तवर्णः शोण शब्दात् विकल्पेन प्राचाम् इत्युक्तम् अतः विकल्पेन ङीष् प्रत्ययः भवति शोणी शोण वोतो गुणवचनात् वा उतः वोतः उदन्तात् गुणवाचिनः उकारान्तः भवेत् गुणवाचकः शब्दः भवेत् तस्मात् विकल्पेन ङीष् प्रत्ययः भवति उदाहरणार्थं मृदुः इति गुणवाचकः शब्दः अतः तस्मात् ङीष् चेत् मृद्वी इति रूपम् अथवा मृदुः उतः किम् उकारान्तात् इत्युक्तम् उतः किं शुचिः शुचि शब्दः गुणवाचकः किन्तु इकारान्तः अतः शुचिः इत्येव ङीष् नास्ति गुणः इति किं गुणवाचकः शब्दः इति किमर्थम् उक्तम् इति चेत् आखु शब्दः आखुः उकारान्तः चेदपि गुणवाचकः मूषिका इत्यर्थः अत्रापि ङीष् नास्ति किञ्च स्त्रीलिङ्गे अपि आखुः इत्येव खरु संयोगोपधात् न खरु शब्दादपि ङीष् न भवति एवम् उपधायां संयोगः वर्तते चेदपि उकारान्तात् ङीष् नास्ति खरुः पतिं वरा कन्या इति अर्थः खरु शब्दस्य कन्या पतिं वरा कन्या किन्तु खरुः इत्येव रूपम् अस्ति प्रत्ययः नास्ति पाण्डुः अत्र पाण्डुवर्णयुक्ता श्वेता इत्यर्थः पाण्डुः इति पुल्लिङ्गे अपि अस्ति महाभारते स्त्रीलिङ्गे अपि पाण्डुः इत्येव तत्र स्त्रीप्रत्ययः न भवति अतः संयोगः अस्ति पथायाम् अतः ङीष् नास्ति अस्तु एवञ्च इदं स्त्रीलिङ्गे एव विकल्पः भवितुमर्हति इति मृद्वी मृदुः मृद्वी किमपि विशेष्यं योजनीयम् मृद्वी लता इति किमपि वदामि चेत् तदा मृद्वी लता अथवा मृदुः लता स्त्रीलिङ्गे एव विकल्पेन रूपद्वयमस्ति स्त्रीप्रत्ययः विकल्पेन भवति अस्तु अग्रे बह्वादिभ्यश्च बह्वादिगणे ये शब्दाः वर्तन्ते तेभ्यः विकल्पेन ङीष् प्रत्ययः अत्र कश्चन विशेषः अस्ति वोतो गुणवचनात् इत्यत्र गुणवाचकः इति पदं प्रयुक्तं गुणो नाम कः इति प्रश्नः तत्र कश्चन श्लोकः वर्तते व्याख्याने अस्ति व्याख्यानमेव पठामि गुणशब्दः बहुषु शास्त्रेषु प्रयुज्यते बहवः अर्थाः अपि सन्ति अत्र गुणः इति शब्देन किं स्वीकर्तव्यम् इति कश्चन समीचीनः भाष्ये विद्यमानः श्लोकः अत्र वर्तते बालमनोरमा व्याख्याने अस्ति अत्र सत्त्वे निविशते पैति पृथग्जातिषु दृश्यते आधेयश्चाक्रियाजश्च सोऽसत्त्वप्रकृतिर्गुणः इति गुणशब्दस्य लक्षणम् उक्तमत्र इति भाष्ये इदं प्राप्तम् इति चिन्तयामि अतः अस्ति इति भाष्ये गुणलक्षणम् उक्तम् कः अर्थः सत्त्वे सत्त्वं नाम द्रव्यं द्रव्ये निविशते अर्थात् समवायि कारणं तत्रैव निविशते समवैति यः सः गुणः सत्त्वे द्रव्ये यः समवाय संबंधेन भवति समवाय संबंधः नित्य संबंधः इति वदन्ति न्यायशास्त्रे एवञ्च सत् द्रव्ये यः समवाय संबंधेन भवति सः गुणः इति लक्षणम् यः सः गुणः द्रव्यमात्र द्रव्ये एव द्रव्यमात्रे द्रव्ये एव यः समवायेन भवति
सः गुणः। किमर्थं द्रव्ये एव इति उच्यते इति चेत् मात्रपदात् सत्ता जातिर्व्यवच्छिद्यते। सत्ता इति काचित् जातिरस्ति, अस्तित्वं सत्ता। सत्ता सर्वत्र अस्ति, न केवलं द्रव्ये, अन्यत्रापि सत्ता वर्तते। अतः यदि पुनः सत्ता समवायसम्बन्धेनैव भवति, जातिद्रव्ययोः अपि समवायसम्बन्धः। एवञ्च यदि सत्त्वे एव सत्त्वमात्र समवेतः इति न उच्यते तर्हि सत्ता अपि गुणः स्यात्, किन्तु सत्ता इति जातिः, गुणो न। अतः द्रव्यमात्र समवेतः इत्यर्थः। द्रव्ये एव, द्रव्ये केवलं समवायसम्बन्धेन विद्यमानः। सत्ता जातिस्तु अन्यत्रापि क्रियायामपि समवायसम्बन्धेन भवति, अतः सः गुणो न इति तस्य व्यावृत्तिः द्रव्यमात्र समवेतः इति कथनस्य प्रयोजनम्। इदानीं पुनः प्रश्नः भवति, द्रव्यमात्र समवेतः इति लक्षणं कृतं चेत्, सत्त्वे निविशते इति उक्तं चेत्, द्रव्यत्वम् इति काचित् जातिः, द्रव्ये एव द्रव्यत्वं भवति, अन्यत्र न भवति। द्रव्यमात्रे समवेतम् इति लक्षणं कृतं चेत् गुणस्य, द्रव्यत्वे अतिव्याप्तिः, द्रव्यत्वं द्रव्ये एव भवति इत्यतः तत्रापि लक्षणसमन्वयः भवति, किन्तु द्रव्यत्वं गुणो न। अतः तस्य व्यावृत्त्यर्थम् अग्रिमं पदं श्लोके निविष्टम् अपैति। कः अर्थः? अपैति, अपएति, अपगच्छति इत्यर्थः। सर्वेषु द्रव्येषु न भवति, केषुचित् द्रव्येषु न दृश्यते, सः गुणः। द्रव्ये समवायसम्बन्धेन भवति, कदाचित् केषुचित् द्रव्येषु न दृश्यते, सः गुणः। उदाहरणार्थम् इदानीं कश्चन कृष्णवर्णः अस्ति, कृष्णवर्णः समवायसम्बन्धेन द्रव्येषु भवति, किन्तु सर्वेषु द्रव्येषु कृष्णवर्णः भवति इति नास्ति, अतः सः गुणः भवितुमर्हति। किन्तु द्रव्यत्वम् एवं न, द्रव्यत्वं तु सर्वेषु द्रव्येषु भवत्येव, द्रव्ये द्रव्यत्वं भवत्येव। अतः अपैति इति पदनिवेशेन द्रव्यत्वस्य व्यावृत्तिः कृता। एवञ्च सत्त्वे निविशते इत्युक्तम् आदौ, सत्त्वे द्रव्ये समवायसम्बन्धेन भवति इति। द्रव्ये समवायसम्बन्धेन द्रव्यत्वम् अपि भवति, अतः तस्य व्यावृत्त्यर्थम् अपैति इत्युक्तं। सर्वेषु द्रव्येषु न भवति इति, द्रव्यत्वं तु सर्वेषु द्रव्येषु भवति इत्यतः तस्य व्यावृत्तिः जाता। एवञ्च सत्त्वे यत् निविशते, यत् अपैति, सः गुणः। इदानीं पुनः प्रश्नः भवति, तर्हि गोत्वम् इति जातिः वर्तते, गोषु विद्यमाना जातिः गोत्वम्। गोत्वं द्रव्ये एव भवति, पुनः घटे गोत्वं न भवति, पटे गोत्वं न भवति, अतः सर्वेषु द्रव्येषु गोत्वं नास्ति। एवञ्च गोत्वम् अपि कश्चन गुणः इति अर्थः स्यात्। अतः उच्यते अग्रिमं पदं योजितं सूत्रे, पृथक् जातिषु दृश्यते। अत्र अस्ति, एवमेव गोत्वे अतिव्याप्तिवारणाय आह पृथक् जातिषु दृश्यते इति। भिन्नासु जातिषु अपि दृश्यते। गोत्वं भिन्नासु जातिषु न दृश्यते, केवलं गवी एव भवितुमर्हति, किन्तु गुणः एवं न। कृष्णवर्णः गवी अपि भवति, अन्यस्मिन् वस्तुनि अपि घटे अपि कृष्णवर्णः भवितुमर्हति। एवं पृथक् जातिषु गोत्वं दृश्यते, पृथक् जातिषु गुणः दृश्यते। अतः पृथक् जातिषु दृश्यते इति कथनेन गोत्वादि जातीनां व्यावृत्तिः अभवत्। एवञ्च लक्षणं किं जातम् इदानीं? सत्त्वे निविशते, अपैति, पृथक् जातिषु दृश्यते यः सः गुणः। गोत्वस्य गोजातीयेष्वेव सत्त्वात्, अग्रिमे पृष्ठे, भिन्नजातीयेषु अश्वादिषु असत्त्वात्
न अतिव्याप्तिः इति भावः। एवम् उक्तं चेदपि क्रिया गुणः इति अर्थः स्यात्। किमर्थं? सत्त्वे निविशते, द्रव्ये एव भवति, समवायसम्बन्धेन क्रिया सर्वेषु द्रव्येषु न दृश्यते। पुनः विभिन्नजातियुक्तद्रव्येषु अपि क्रिया भवति, गविक्रिया भवति, घटे अपि क्रिया भवति, अतः क्रियापि गुणः इति अर्थः स्यात्। तस्मात् पुनः अत्र पदं योजितं सूत्रे आधेयश्च अक्रियाजश्च। आधेयो नाम उत्पाद्यः, अक्रियाजो नाम अनुत्पाद्यः। आधीयते उत्पाद्यते इति आधेयः उत्पाद्यः, अक्रियाजः अनुत्पाद्यः। एवञ्च यः गुणः सः उत्पाद्यत्व अनुत्पाद्यत्वाभ्यां विविधः। गुणः उत्पाद्योऽपि भवति अनुत्पाद्योऽपि भवति। नित्ये द्रव्ये अस्ति चेत् अनुत्पाद्यः गुणः, अनित्ये द्रव्ये वर्तते चेत् गुणः उत्पाद्योऽपि भवति। एवञ्च गुणः द्विविधः, किन्तु क्रिया सर्वदापि उत्पाद्या एव, अनुत्पाद्या क्रिया इति नास्ति। अतः उत्पाद्यः अनुत्पाद्यश्च इति योजनेन क्रियायाः अपि व्यावृत्तिः जाता। अस्तु। एवञ्च इदानीं लक्षणं जातं सत्त्वे निविशते, द्रव्ये एव समवायसम्बन्धेन भवति, अपैति केषुचित् द्रव्येषु न भवति, पृथक् जातिषु दृश्यते, पृथक् जातीयेषु द्रव्येषु भवति, आधेयश्च अक्रियाजश्च उत्पाद्यः अनुत्पाद्यश्च इति एवम् एतावान् परिष्कारः कृतः। एवमपि द्रव्ये एव अतिव्याप्तिः इति पुनः द्रव्यं द्रव्ये एव भवति। यतः अवयवद्रव्येषु द्रव्यम् इति घटः अवयवपदार्थेषु भवति इति स्वीक्रियते। पुनः तत् विजातीयपदार्थेष्वपि भवितुमर्हति। ततः तस्त्रापि अतिव्याप्तिवारणाय अन्तिमं पदं प्रयुक्तम् असत्त्वप्रकृतिः। सत्त्वं नाम द्रव्यम्, अद्रव्य द्रव्यभिन्नः इत्यर्थः। द्रव्यभिन्नः यः सः गुणः। एवञ्च द्रव्यभिन्नः द्रव्ये एव समवायसम्बन्धेन विद्यमानः, सर्वेषु द्रव्येषु अविद्यमानः, पृथक् जातीयेषु द्रव्येषु विद्यमानः, उत्पाद्यत्व अनुत्पाद्यत्वाभ्यां द्विविधः यः सः गुणः इति गुणस्य लक्षणम्। एतादृशः गुणः अस्मिन् सूत्रे विवक्षितः। भवतो गुणवचनात् इत्यत्र गुणः इति पदेन एतादृशः पदार्थः स्वीक्रियते। अस्तु। इदं समीचीनं लक्षणम् अत्र वर्तते, भाष्ये विद्यमानमिदम्। प्रश्नः अस्ति अत्र? अग्रे बह्वादिभ्यश्च इति अग्रिमं सूत्रम्। बह्वादिः कश्चन गणः अस्मिन् गणे ये वर्तन्ते तेभ्यः ङीष् विकल्पेन भवति इत्यर्थः। बह्वी बहुः, बह्व्यः बालिकाः अथवा बहवः बालिकाः उभयथापि प्रयोगः सिद्ध्यति। अतः विकल्पेन ङीष् अस्ति। एवम् अग्रिमं सूत्रं कृत् इकारात् अक्तिनः गणसूत्रमिदम्। कृदिकारात् कृत् प्रत्ययस्य कृतः यः इकारः तदन्तात् अक्तिनः तिन् प्रत्ययस्य इकारः न भवेत्। कृत् प्रत्ययस्य इकारः किन्तु तिन् प्रत्ययस्य न भवेत्। तादृशशब्दात् विकल्पेन ङीष् भवति। अतः उदाहरणार्थं भ्रातृशब्दः, अत्र त्रिप् इति कश्चन प्रत्ययः। एवञ्च
अस्मात् ङीष् विकल्पेन, अतः रात्रिः इत्यपि रूपं रात्रि इत्यपि रूपम् अस्ति। सर्व अग्रिमं गणसूत्रमस्ति सर्वतः अक्तिन् अर्थात् इत्येके। कृत् प्रत्ययस्य भवेदिति न यः कोऽपि इकारान्तः शब्दः अक्तिन् अर्थः तिन् प्रत्ययस्य अर्थे नास्ति। सर्वतः सत्यं सर्वथा कृदिकारः इत्येव न कृदिकारः भवितुमर्हति अकृदिकारोऽपि भवितुमर्हति। तिन् प्रत्ययस्य अर्थे न भवेत् तादृशात् ङीष् भवति इति द्वितीयस्य गणस्य इति केचन वदन्ति इति एके। शकटि शब्दः अव्युत्पन्नः तस्मादपि अत्र ङीष् भवति चेत् शकटिः शकटी इति रूपद्वयम्। अग्रे अक्तिन् अर्थात् तिन् प्रत्ययस्य अर्थः यः तस्मिन् अर्थे अक्तिन् अर्थात् इति उक्तं। किमर्थम् इत्युक्ते अजननिः अजननिः इत्यत्र नञि उपपदे नञ् न नञि उपपदे जनधातोः अनिप्रत्ययः अनिप्रत्ययः तिन् प्रत्ययस्य अधिकारे अस्ति। अतः तिन् अर्थे विद्यमानः अयं प्रत्ययः तस्मात् अस्मात् ङीष् न भवति अक्तिन् अर्थात् इति उक्तत्वात्। तिन्नन्तत्वाद् अप्राप्ते विध्यर्थं पद्धति शब्दः गणे पठ्यते। अस्मिन् बहुवादिगणे पद्धति शब्दः अस्ति। अयं तिन्नन्तः अतः सूत्रेण गणसूत्रेण निषेधः कृतः आसीत् किन्तु पाठात् अस्मिन् गणे अस्यापि ङीष् भवति। अतः पद्धतिः पद्धति इति रूपद्वयम्। हिमकाशि हतिषुच इति सूत्रेण पादशब्दस्य पद इति आदेशः अतः पद्धतिः इति रूपं सिद्ध्यति। अस्तु अस्तु अग्रिमे पाठे स्वीकुर्मः। इतः परं पुंयोगादाख्यायां पुंयोगसम्बद्धात् सूत्रम् इतः आरभ्य अग्रिमाणि सूत्राण्यपि तत्सम्बद्धानि सन्ति। द्वित्राणि सूत्राणि एतत् सम्बद्धानि एव। ततः परं बहुव्रीहिसमाससम्बद्धानि सूत्राणि वर्तन्ते। अतः तत् एकथैव स्वीकुर्मः। अस्तु प्रश्नः अस्ति वा? किं बहुः बहु बह्वीः इति स्त्रीलिङ्गे वा बहुः अथवा बहुः बहु बहवः बहवः स्त्रियः पुल्लिङ्गे यथा प्रयोगः तद्वदेव अथवा बह्व्यः स्त्रियः विकल्पेन स्त्री प्रत्ययः। बहवः इति पुल्लिङ्गबहुवचनं वा? सत्यं पुल्लिङ्गबहुवचनं। बहवः बालिकाः इति प्रयोगः साधुर्वा इति सत्यम् इदानीमेव दृष्टं खलु। ङीष् प्रत्ययः विकल्पेन इत्युक्तम्। बह्वादिभ्यश्च एभ्यः वा ङीष् स्यात् इत्युक्तम्। बह्वी बहुः ङीष् प्रत्ययः विकल्पेन चेत् यदि स्त्रीलिङ्गे ङीष् प्रत्ययः नित्यं भवति इत्यस्ति तर्हि बह्व्यः इत्येव प्रयोक्तव्यम् इति वक्तुं शक्यते। बह्व्यः स्त्रियः इति। यदि विकल्पः चेत् बहवः स्त्रियः इत्यपि शक्यते बह्व्यः स्त्रियः इत्यपि शक्यते। एवं बह्वी बह्व्यो बह्व्यः सत्यं। स्त्री नदी नद्यो नद्यः इति नदी शब्दवत् रूपाणि अस्ति प्रत्ययान्तः खलु वयं। किन्तु स्त्री प्रत्ययः विकल्पेन अस्ति अतः विकल्पेन एव प्रयोगः। बह्व्यः स्त्रियः बहवः स्त्रियः। अस्तु अन्यः कोऽपि प्रश्नः अस्ति वा? अस्तु तर्हि अत्र समापयामः। अग्रिमं सूत्रम् अग्रिमे पाठे स्वीकुर्मः। मङ्गलं मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते।